सुप्रभातं स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयं विद्याधनम् इति पाठस्य अभ्यासं सम्पादयामः। तत्पूर्वं सर्वेषां श्लोकानां सस्वरगानं गायामः। न चौरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारी व्यये कृते वर्धत एव नित्यं विद्याधनं सर्वधनप्रधानम्। न चौरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारी व्यये कृते वर्धत एव नित्यं विद्याधनं सर्वधनप्रधानम्। विद्या नाम नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनम्। विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः। विद्या बन्धुजनो विदेशगमने विद्या परा देवता। विद्या राजसु पूज्यते न हि धनं विद्या विहीनः पशुः। विद्या नाम नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनम्। विद्या भोगकरी यशः सुखकरी विद्या गुरूणां गुरुः। विद्या बन्धुजनो विदेशगमने विद्या परा देवता। विद्या राजसु पूज्यते न हि धनं विद्या विहीनः पशुः। केयूरान विभूषयन्ति पुरुषं हारान चन्द्रोज्ज्वला। न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजाः। वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते। क्षीयन्तेऽखिलभूषणानि सततं वाग्भूषणं भूषणम्। केयूरान विभूषयन्ति पुरुषं हारान चन्द्रोज्ज्वला। न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजाः। वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते। क्षीयन्तेऽखिलभूषणानि सततं वाग्भूषणं भूषणम्। विद्या नाम नरस्य कीर्तिरतुला भाग्यक्षये चाश्रयः। धेनुः कामदुघारतिश्च विरहे नेत्रं तृतीयं च सा। सत्कारायतनं कुलस्य महिमा रत्नैर्विना भूषणम्। तस्मादन्यमुपेक्ष्य सर्वविषयं विद्याधिकारं कुरु। विद्या नाम नरस्य कीर्तिरतुला भाग्यक्षये चाश्रयः। धेनुः कामदुघारतिश्च विरहे नेत्रं तृतीयं च सा। सत्कारायतनं कुलस्य महिमा रत्नैर्विना भूषणम्। तस्मादन्यमुपेक्ष्य सर्वविषयं विद्याधिकारं कुरु। एवं चत्वारः श्लोकाः अस्माभिः सस्वरम् अभ्यस्ताः। इदानीम् अभ्यासं सम्पादयामः। विद्याधनम् इति पाठस्य अभ्यासः। Today we are going to discuss about the exercises of the lesson Vidyadhanam.
प्रथमः अभ्यासः एवम् अस्ति। उपयुक्तकथनानां समक्षम् आम्, अनुपयुक्तकथनानां समक्षं न इति लिखताम्. If the statements are given are right, you have to write am. If the statements given are wrong, then you have to write na. Am yes, na no. इदानीं पठामः प्रथमं वाक्यानि, अनन्तरं शुद्धाशुद्धतां विचारयामः। प्रथमं वाक्यं विद्या राजसु पूज्यते। द्वितीयं वाग्भूषणं भूषणं न। तृतीयं वाक्यं विद्याधनं सर्वधनेषु प्रधानम्। चतुर्थं वाक्यं विदेशगमने विद्या बन्धुजनः न भवति। अन्तिमं सर्वं विहाय विद्याधिकारं कुरु। प्रथमं वाक्यं विद्या राजसु पूज्यते। Knowledge is respected by kings. Is it true? Yes. Vidya rajasu pujyate. Am. Vagbhushanam bhushanam na bhavati. The decoration of your sweet words are not at all decorations. Is it? No. Vagbhushanam bhushanam na इत्यस्य उत्तरं न। विद्याधनं सर्वधनेषु प्रधानम्। The wealth of the knowledge is most important wealth among all the wealths. Is it true? Yes. आम उत्तरम् आम। विदेशगमने विद्या बन्धुजनः न भवति। When you land in the foreign, your knowledge will not be your friend. Is it? No. Na. Uttaram na. Sarvam vihaya vidyadhikaram kuru. Leave everything and start studying. Is it yes? Yes. Am. Punarekavaram pashyamaha uttaraih sah. Vidya rajasu pujyate. Am. वाग्भूषणं भूषणं न। विद्याधनं सर्वधनेषु प्रधानम्। आम्। विदेशगमने विद्या बन्धुजनः न भवति। न। सर्वं विहाय विद्याधिकारं कुरु। आम्। द्वितीयः अभ्यासः अधोलिखितानां पदानां लिङ्गं विभक्तिं वचनञ्च लिखताम्। वयं जानीमः त्रयः लिङ्गाः सन्ति। ते के पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्गाः। विभक्तयः सप्त सन्ति। प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी संबोधनञ्च। एवम् अनन्तरं वचनानि त्रीणि वचनानि। एकवचनं, द्विवचनं, बहुवचनम् इति त्रीणि वचनानि सन्ति। इदानीं पदानां परिचयः स्पष्टरूपेण प्राप्तव्यः। इदानीं नरस्य, नरस्य इति पदम् अस्ति। तस्य लिङ्गं पुल्लिङ्गं नरः इति। विभक्तिः नरः नरौ नराः, नरं नरौ नरान्, नरेण नराभ्यां नरैः, नराय नराभ्यां नरेभ्यः, नरात् नराभ्यां नरेभ्यः, नरस्य। अर्थात् षष्ठी विभक्तिः। वचनम् एकवचनं। नरस्य पुल्लिङ्गं, षष्ठी विभक्तिः, एकवचनम्। स्पष्टम्? द्वितीय पदं पश्यामः। गुरूणाम्। उकारान्तः पुल्लिङ्गः गुरुशब्दः। किं लिङ्गं? पुल्लिङ्गं। शब्दः कथं चलति? गुरुः गुरु गुरवः, गुरुं गुरु गुरून्, गुरुणा गुरुभ्यां गुरुभिः, गुरवे गुरुभ्यां गुरुभ्यः,
गुरोः गुरुभ्यां गुरुभ्यः गुरोः गुर्वोः गुरूणां षष्ठी विभक्तिः बहुवचनम् गुरूणां पुल्लिङ्गः षष्ठी विभक्तिः बहुवचनम् केयूराः इति अस्ति पुल्लिङ्गे रामशब्दवत् रामः रामौ रामाः केयूरः केयूरौ केयूराः अर्थात प्रथमा विभक्तिः बहुवचनम् केयूराः पुल्लिङ्गं प्रथमा विभक्तिः बहुवचनम् कीर्तिं कीर्ति इकारान्त स्त्रीलिङ्गः कीर्ति शब्दः कीर्ति स्त्रीलिङ्ग शब्दः कथं प्रचलति कीर्तिः कीर्ति कीर्तयः कीर्तिम् इति द्वितीया विभक्तिः एकवचनं कीर्तिं स्त्रीलिङ्ग द्वितीया विभक्तिः एकवचनं भूषणानि अकारान्त नपुंसकलिङ्ग भूषण शब्दः किं लिङ्गं नपुंसकलिङ्गं भूषणं भूषणे भूषणानि फलं फले फलानि इति वर्तते भूषणं भूषणे भूषणानि प्रथमा विभक्ति अथवा द्वितीया विभक्ति फलं फले फलानि फलं फले फलानि भूषणं भूषणे भूषणानि भूषणं भूषणे भूषणानि इति भवति तस्मात् नपुंसकलिङ्गं प्रथम अथवा द्वितीया विभक्तिः बहुवचनम् एवं बहुवचनं भवति पुनरेकवारं पश्यामः नरस्य पुल्लिङ्ग षष्ठी विभक्ति एकवचनं गुरूणां पुल्लिङ्ग षष्ठी विभक्ति बहुवचनं नरस्य षष्ठी विभक्ति एकवचनं गुरूणां षष्ठी विभक्ति बहुवचनं केयूराः पुल्लिङ्ग प्रथमा विभक्ति बहुवचनं कीर्तिं स्त्रीलिङ्ग द्वितीया विभक्ति एकवचनं भूषणानि नपुंसकलिङ्ग प्रथमा अथवा द्वितीया बहुवचनम् एवं वयम् अद्य अभ्यासद्वयं साधितवन्तः अग्रिमकक्षायाम् अनन्तर अभ्यासान् पठिष्यामः भवतु शुभदिनं भवतु अनुदिनं सर्वेपि छात्राः श्रद्धया चतुर्णाम् अपि सुभाषितानां कंठस्थीकरणं कुर्वन्तु एते श्लोकाः अवश्यं कंठस्थीकरणीयाः एते श्लोकाः भवतां श्लोकवाचनस्पर्धायां सहकुर्वन्ति भवतु शुभदिनं भवतु अनुदिनं धन्यवादाः।